महोदयः, अस्माकं महाविद्यालयस्य प्राचार्य डाक्टर् किशन् पवार् महोदयः, उपप्राचार्य डाक्टर् सत्यवान् हानेगावे महोदयः, मुम्बै गुजराती सङ्घटनस्य सञ्चालकः श्री भावेशभाई मेहता महोदयः, पदवीमहाविद्यालयस्य गुजरातीविभागप्रमुखः डाक्टर् हितेश पण्ड्या, कनिष्ठमहाविद्यालयस्य गुजरातीविभागप्रमुखः डाक्टर् प्रीति दवे महोदया, गुजराती विषयस्य प्राध्यापकः सागर चोटालिया महोदयः, सर्वेषां हार्दं हार्दं स्वागतम्। अद्यतनवर्षस्य गुजराती साहित्यमण्डलस्य उद्घाटन समारोहे उपस्थितः तस्माकं अभिभावकानां तथा इतर गण्यमान्य अतिथीनां च हार्दिकं स्वागतम्। अस्माकं अद्यतनवर्षस्य थीम नाम विषयः अस्ति संवाद सम्बन्धोनो। मनुजः स्वभावतः सामाजिकजीवः, सामाजिकीकरणस्य संवादस्य च अनुषङ्गेण अस्माकं मनुष्यजातेः कृते बन्धसम्बन्धानां स्थापयितुम् आवश्यकी एव। एते बन्धसम्बन्धाः जटिलस्य मानवजालस्य सम्भवत् वर्तन्ते। एते बन्धाः भावनिक अनुबन्धान् जनयन्ति। वयं सर्वे एतादृशेण भावनिक अनुबन्धरूपेण नाम अस्माकं मातृभाषां गुजरातीं प्रति अनुरागेण परस्परं सुबद्धाः सन्तः अत्र सम्मिलितः। अतः कार्यक्रमम् आस्वादयितुं सिद्धाः भवामः। अस्माकं मनसि दृढमूलं गुजरातीभाषासु उत्सवरूपेण अनुभवामः। पुनरेकवारं भवतां सर्वेषां स्वागतं। पूरि धन्यवादः।